हरिः ओम् आचम्या अच्युताय नमः गोविन्दाय नमः। ओम गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। नादं समयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। हरिः ओम् नमः सतसे नमः सतसे नमः सखीनां भ्रोगानाशक्युषे नमो दिवै नमः पृथिव्यै सप्रसाम्ये गोपायाः यागदव्याः समहसुतः ताम् इन्द्रियाणि मदकुरुः सर्वमायुः उपाश्रिताः सर्वेभ्यः श्री ब्राह्मणेभ्यो नमः। प्रणम्याः अशेषे हे वर्षते भवत्पादमूले मयाः समर्पिताम् इमां सवर्णी व्यक्तिन्दे दक्षिणा इव यथोक्ताः दक्षिणा इवाः श्रीकृत्याः अनयानां यजमानस्य सङ्कल्पविधानेन शुभे शोभने मुहूर्ते आद्यप्रभवनः द्वितीयः श्री वेदवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे ब्रह्मपादे जम्बोद्वीपे भारतवर्षे भरतखण्डे शकाब्दे मेरोः दक्षिणे पार्श्वे अस्मिन् वर्तमाने व्यवहारिक चान्द्रमानेन षष्टिसंवत्सराणां मध्ये उत्तरायणे ग्रीष्मऋतौ ज्येष्ठमासे शुक्लपक्षे सप्तम्यां सुवेतो वासरः वासरस्तु मृगवासरा युक्तायाम् आश्लेषा नक्षत्र युक्तायां शुभनक्षत्र शुभयोग शुभकरण एवं गण विशेषण विशिष्टायाम् अस्यायां शुभदितौ अस्य गोत्रोद्भवस्य देवगोत्रोद्भवस्य पूरटाद नक्षत्र जातस्य कुम्भराशौ जातस्य ओल्घा नामधेयस्य देवगोत्रोद्भवस्य सन्ध्यै नामधेयस्य देवगोत्रोद्भवस्य लेनाढा नामधेयस्य आंड्रे नामधेयस्य अस्य देवगोत्रोद्भवस्य सह कुटुंबानां क्षेमस्थैर्यवीर्यविजयाभयायुः आरोग्य ऐश्वर्याणाभिवृद्ध्यर्थेन अस्याः आयुष्य होमार्घ्यम् आयुष्य पूजां च अद्य करिष्ये। आदौ प्रथमतः श्री महागणपति आराधनेन अद्य करिष्ये। वक्रतुण्ड महाकाय कोटिसूर्य समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। श्री महागणाधिपतये नमः। ध्यायामि ध्यानं गणपतिं नमामहे कविं कवीनामुपस्थावस्तवं ज्येष्ठराजं ब्रह्मणस्पदान शृण्वन्नोदभिषेदसादनं। श्री महागणाधिपतये नमः। ध्यायामि ध्यानं समर्पयामि श्री महागणाधिपतये नमः। आवाहयामि श्रीमन्महागणाधिपतये नमः। ध्याक्षतां समर्पयामि श्रीमन्महागणाधिपतये नमः। विद्योपाद्यं पाद्यं समर्पयामि श्रीमन्महागणाधिपतये नमः। अर्घ्यमर्घ्यं समर्पयामि श्रीमन्महागणाधिपतये नमः। शुद्धोदकस्नानं समर्पयामि श्रीमन्महागणाधिपतये नमः। हरिद्राकुङ्कुमचूर्णं समर्पयामि श्रीमन्महागणाधिपतये नमः। दिव्य श्रीचन्दनं समर्पयामि श्रीमन्महागणाधिपतये नमः। शुभकाय नमः अनन्ताय नमः श्रीमन्महागणाधिपतये नमः। श्रीमन्महागणाधिपतये नमः। गणाध्यक्षाय नमः श्रीमन्महागणाधिपतये नमः। हेरम्भाय नमः। ओम श्री महागणाधिपतये नमः। स्वर्णकर्णाय नमः। श्रीमन्महागणाधिपतये नमः। नवपूर्वजाय नमः। ओम गजाननाय नमः। ओम मूषिका वागनाय नमः। ओम मोदकास्ताय नमः। तामरकर्णाय नमः। ओम नीलम्बरसूत्राय नमः। ओम गजाननाय नमः। ओम धिमकाय नमः। धिमकाय नमः। प्रमुखाय नमः। सुप्रदीपाय नमः। सुखानिलये नमः। सुराध्यक्षाय नमः। सुरादित्याय नमः। महाकालाय महाबलाय नमः। उन्मत्तकेशाय नमः। परञ्जति नमः। समस्ते गन्नादाय नमः। ऐश्वर्यकारकाय नमः। श्रीमण्डूकाय नमः। ओर्मवराहाय नमः। मूलप्रकृति नमः। आधारशक्ति नमः। श्रीमहागणाधिपतये नमः। नानाविधपरिमलपुष्पाणिकां समर्पयामि श्रीमन्महागणाधिपतये नमः। दिव्यधूपमाग्रापयामि धूपोऽयं प्रति गुह्यतां श्रीमन्महागणाधिपतये नमः।
धूपमात्रापयामि दीपं दर्शयामि श्रीमन्महागणाधिपतये नमः आनन्दाः कर्पूरनीराजनं दर्शयामि गणानां त्वा गणपतिं नमामहे कविं कवीनामस्तावपदं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान् शृण्वन्नोतिभिश्चेदसादनं श्रीमहागणाधिपतये नमः आनन्दकर्पूरनीराजनं सन्दर्शयामि नीराजनामि तत्सत्ताचमनीयं समर्पयामि आत्मरक्षणाय रक्षणाय रक्षान्धारयामि कलशस्य मुखे विष्णु कणे समानमाः ब्रह्मा माजे मातृगुणाजिताः कुक्षौत्सागरः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदो यजुर्वेदो सामवेदो अथर्वः अङ्गैः सर्वेषु कलशामुसमासिताः अत्र गायत्री सावित्री नारायण समासिताः ॐ श्री महादेवा गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु कलशे लक्ष्मी नारायणाभ्यो नमः उमा महेश्वराभ्यो नमः वाणी हिरण्यगर्भाभ्यो नमः श्रीपुरसराभ्यो नमः सीतारामाभ्यो नमः ग्रहदेवताभ्यो नमः ग्रामदेवताभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः मातृभ्यो नमः पितृभ्यो नमः गुरुभ्यो नमः आचार्यभ्यो नमः सर्वेभ्यः श्रीवैष्णवेभ्यो नमः संकल्पदानेनास्याः यजमानस्याः सर्वग्रहदोषनिवारणार्थेन अस्याः स्वस्तिविद्याः वाचनं करिष्ये वस्त्राजके ब्रह्मणा वर्तमानः दासासेजमानो हविर्भिः हेडमानो वन्यहमोदृशकं समानः आयुप्रमोचे सकलदेवतादिवदं वरमावाहयामि धर्मस्य इदमासनम् इदमर्चनमर्पणे सर्वेभ्यः श्रीब्राह्मणेभ्यो नमः दधिर्गामिन्नोकार्यशब्दिष्णोरस्वस्वादिनः सरविनामकाकृतेवर्ण आयोगं सितारसितः भोयिष्ठमयोगवस्थानभोध्ये ददातनः महेरणाय सच्चषे यावश्यपदभारसः तस्य वादेयनः औषधीरो मातरः तस्मारङ्गमामवयस्वक्रियाय जन्मधा आपोदनयिताननः हिरण्यवर्णाशुर्यपावकायाशुजातकस्य भोयाश्विन्द्रः अग्निया गर्भन्तजले विरूपास्तानाभ्यश्विश्वाना भवन्तु यासां राजानो यातमन्येः सत्यामृतेः यापावकास्तानाभ्यश्च कृष्णा भवन्तु यासां देवादिविक्रमन्तिवत्सर्यामन्तरिक्ष बहुधा भवन्ति यापयति शुक्रास्तानाभ्यश्च कृष्णा भवन्तु श्रीरमाशक्तुषा पश्यता पश्यमयातमहोपाश्वासधस्वजन्येः भागं अग्ने गमृत्सदोहवे भौमैवच्च फलमो जनिदत्ता भवमानसवज्जनामविप्रेणविसर्जने यपोदासमातमा पुरन्तमा देवजनाः पुरन्तमनवो धीराः आयवः जातवेदः पवित्रवत् पवित्रेण पुराहिमा शुक्रेण देवदीर्घते तत्त्वं रणोयते पवित्रमर्षते अग्ने विदधमन्तरा ब्रह्मतेन पुरीमहे वैश्वदेवी पुनते देव्यागात् यस्मै महवेस्तनमाविदपुट्टाः दयामदत्तस्रमाध्येषो मयकृस्यावन्तयोरहीना वैश्वानरो नत्वगर्भा पुनातो पातप्राणेन शिरोमयोः द्यावा पृथिवी पायसा वयोभिः ऋता बलियज्ञयेवा पुनीता बृहत्पतिभिः सवितिष्ठैः फलिः सुरेष्ठैः तमभिः अग्ने दक्षैः पुनाहिमा येन देवा अपरता येनापो दिव्यङ्गतः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे पावमाने सर्वगम्भूतमस्मादे ऋषमं मातरस्मनः मावमानेभ्यो अद्ये ऋषमिताभिवगन्तसं तस्मै सरस्वती दुहे चेदगं सर्वेर्भदोदगं भावमाने सत्पुरः इमं लोकपदो अमामर्थमध्यर्जुनः देवेभ्येवै समावृताः भावमाने स्वस्तेयेः सुदिगाहे प्रयुच्युतः ऋषभिः संवृतो रसा ब्राह्मणेषु अमृतं वितं येन देवा पवित्रेण आत्मानं प्रदेशताः येन सहस्रहारेण तेन ब्रह्मदेवयं भूतब्रह्मपुरीमहे इन्द्रस्तुनीते सहमा पुरातो समस्तवर्णसमेत्याः यतो राजा जातवेद्या भोजयन्ता पुरातो भूत्वस्वः तच्चन्द्रा पुरीमहे गातुं यज्ञाय दैवीः स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः भूत्वन्तिका च भेषजम् तन्नो अस्तु द्विपदे चतुष्पदे ॐ शान्ति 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 शान्तिरस्तु पुष्टिरस्तु सुष्टिरस्तु दुष्टिरस्तु अविघ्नमस्तु आयुष्यमस्तु धनभाग्यसमृद्धिरस्तु अरिष्टनमस्तु यत्पापं तत्र निरतमस्तु प्राच्येन गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु कावेरी तुङ्गभद्रा च पञ्चगङ्गा प्रकीर्तिता
भागीरथी प्रकृत्या च पंचगंगा प्रकीर्तिताः संकल्पित प्रकारेण अद्य करिष्यास्याः अस्याः वोल्कानाम्याः उत्तराषाढचक्रे नक्षत्रे कुम्भराशोजावायाः मदेस्या नामदेस्या लनामदेस्या देवगोत्रध्वस्य आंध्रे नामदेस्या अस्याः पुरुषः कुटुम्बानां रुद्राभिषेकानन्तरं करिष्ये सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रभाक् सभोमिं विश्वतो भूत्वा अत्यधिष्ठदशामूलं पुरुषदेवेन यद्भूतं यद्रम्यामृतस्य श्रेषाणः यदन्नेनातिरोहति मानस्य महिमा अरोध्यायागच्छ पुरुषः हरिपुत्रादो श्रेषा भवात्मनः ततो निश्यम्यक्रामते शासनामसरे अरे तस्मात् विराडजायत विराजो अधिपुरुषः स जातो अक्षरिक्षत पश्चात् भूरिमतो पुरुषं जातं यतः येन देवा अययन्तः ताज्यादशक्षये तस्मात् यज्ञासर्वभूतः स्वतस्मानि जज्ञे चन्दाकं यजज्ञे तस्मात् यजस्तस्मादजायः यत्पुरुषं यददुः सर्वाणि रूपाणि विचित्रधीरः नामानि कृत्वा अभिवन्ददास्ते आता पुरस्ताय मुराजहार चक्रप्रविद्वान् प्रजितस्वतस्वः तमेवं हित्वा नृत इह भवति नान्यपन्था विजयाय विद्यते यज्ञेन यज्ञमयनं देवाः स्वानि धर्माणि प्रमाण्यासन् ते अनाहं महिमानं कृतन्ते यत्र पूर्वे नाशाकं चिदेवाः आद्य सम्भोधः प्रतिकीरताच्च विश्वकर्मसमवतादि तस्य त्वष्टाभिदद्रोपरेति यत्पुरुषस्य विश्वमाना नमस्ते वेदाः वेदं पुरुषं महान्तम् आदित्यभरणं तमतः त्वमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यदाय प्रजापतिश्च नर्गैणे अन्धः अजायमानो बहुधा जायते तस्य धीरा परिणामन्ते मनीषीणां मदरक्षन्तु वेदतः यो देवेभ्यो गातरै यो देवानां पुरोहितः पूर्वो यो देवेभ्यो
देवा असंहते श्रीश्चते लक्ष्मी जगद्योः अहोरात्रे पागे नक्षत्राणि रूपम् अश्विनौ जातम् इष्टं मनिषाण अमं मनिषाण सर्वं मनिषाण ॐ पश्यं योरावृणीमहे घातं यज्ञाय घातं यज्ञपतये स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः गोत्वन्त्रिकाभ्यपेषजम् तन्नो अस्वस्तिमतेः सञ्चरुष्मदे ॐ शान्ति शान्ति शान्तिः हिरण्यवर्णाहरिणे सुवर्णरजतपरा चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः जातवेदो हरिणे सुवर्णरजतपरा चन्द्रां हिरण्मयीं लक्ष्मीं ध्यातवेदो नमावः ताम् आवह जातवेदो लक्ष्मीमसगामिनीं यस्यां हिरण्यं विन्द्येयं नामश्वं पुरुषानहम् अश्वभोर्वाधराद्याः अश्विना सत्त्वबोधिनी श्रियं देवी उपस्महे शीर्मा देवी तां स्मोमिका हिरण्यप्राकारामासां ज्वलन्तीं युक्तां तर्पयन्ति पत्नी स्थितां पद्मवर्णां स्वामिहोपत्वये श्रियं चन्द्रां प्रभाषां यशसां फलन्ते श्रियं लोके देवदुत्तमुदारां तां पद्मनीं शरणमहं प्रलभ्ये लक्ष्मी मे नन्दतां आदित्यवह्ने सपतो विदातो वनस्पतिक्षरक्षोतबिल्वः तस्य फलाय तपसानमन्त्रमायान्तायाश्च भाग्य अलक्ष्मेः उपैतुमादेव सककीर्तिं च परिदासः आधुर्भूतो कीर्तिराद्धं च दातु मे धृत्विभाषामलां ज्येष्ठां लक्ष्मीनाशयाम्यहम् अभूतमदभद्रन्यासानन्दतमे गृहात् गन्धद्वारान्वारुषानित्यमुक्ताकरीचिनी ईश्वरीकं सर्वभूताहां त्वामिहोपत्वये श्रियम् मनसक्काममाहूतिं वासस्य वसीमहे पशूनां रूपमन्यस्य कर्धमेन प्रजाभूता मयसम्भव कर्दमा श्रियं भासय मे कुले मातरं पद्ममालिनी आवस्रन्तु श्रद्धानि नित्येतवत मे गृहे निजदेवीं मातरगं श्रियं भासय मे कुले आत्रां पुष्करणे पुष्टिं सुवर्णां हेममालिनी सूर्याभिरण्मयीं लक्ष्मीं जातवेदो ताम आवह जातवेदो लक्ष्मी मनसगामिनीं यस्यां हिरण्यं प्रभूतं गावो ध्यास्योऽस्मान् नित्येयं पुरुषानहं पद्मवतीये पद्मनि पद्महस्ते पद्मालये पद्मधराय दासी विश्वप्रिये विश्वमनोरपूरे त्वत्पादपद्मं मयि तन्निधत्ता श्रीयेषातश्रिय आदित्याय प्रियं वयोः तुभ्यो दधातु प्रिय
देवी गं शरणमहं प्रपद्ये सुरसितरसे नमः अग्ने त्वं वारयामर्यो मनसा गृणाना पाकं भोज्यविदातनूनां प्रणादिकं दहमानमुग्नमग्निगुं कुबेम परमार्थदस्तात् मनस्मरिते तद्गानि विश्वासामध्येषो अधिकृतार्जैः तद्नोतिकमेभ्यो अध्वरेषु सनाच्च होतानुभ्यश्च तद्भिः धनवं विप्रयत्वात्मभ्यन्तौ भगमाय जत्वा गोभिर्दुष्टमयुजो निचित्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवी लोकविदाधयन्ता ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात् ॐ नमो भगवन् विश्वेश्वराय महादेव्याय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्नि रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ नमो भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ नमो भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यभावे शैधान्याय च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमो नमः श्रीधराय तुषीपते पतीनां पतये नमो नमो भप्लुसाय विद्याधिने अन्नानां पतये नमो नमो अधिकेशायोपभीतिने पुष्टानां पतये नमो नमो भवन्तये पादवस्त्रदौषधीनां पतये नमो नमो वृक्षैरोषाय क्रन्धयते पथीनां पतये नमो नमो वृक्षवीताय धावते सत्त्वानां पतये नमो नमो श्रिकाहिभ्यो मुष्टतां पतये नमो नमो विष्णेचरे गिरिचराय कुलञ्झानां पतये नमो नमो युष्मभ्यो तन्भाभ्यक्षभो नमो नमो आतन्भाने प्रदिदानेभ्यक्षभो नमो नमो आयुभ्यक्षो विभ्युत्यक्षभो नमो नमो तिष्ठभ्यो धावभ्यक्षभो नमो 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 अश्वेभ्यो अश्वपदेभ्यक्षभो नमो नमो रातेभ्यो भ्रातपदेभ्यक्षभो नमो नमः नमो भवाय च रुद्राय च नमः सर्वाय च वसुपतये च नमो नीलग्रीवाय शितिकण्ठाय च नमः कवत्रे च युक्तगीताय च नमः सहमानाय सततं भने च नमो गिरिजाय च देभिष्टाय च नमो मेदुष्टभाय च चेतुमदे च नमो अत्राय च वामनाय च नमः बृहति
च प्रथमाय च नमो आचवे च अजराय च नमो दीर्घाय च नमो गोप्याय च आवसुन्ध्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमो गोपजाय च सबरजाय च नमो मध्यमाय च काभर्याय च नमो जगन्याय च बुद्ध्यमाय च नमो सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः संभवे च नमो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः कीर्त्याय च पूज्याय च नमः पाद्याय च नमः अपरगुणमानाय च विज्ञते च नमः अक्किरिकेभ्यो वृक्किरिकेभ्यो नमो अक्किरिकेभ्यो देवानां हृदयेभ्यो नमो विच्छिन्नकेभ्यो देवानां हृदयेभ्यः नम आविर्नकेभ्यो देवानां हृदयेभ्यः द्रापे अंधदस्मधिं दरिद्रं नीललोहितं येषां पशूनां माभिर्मो रोमो येषां किञ्चनाभवत् ॐ शान्ति शान्ति शान्तिः नमो भागे ह्याचोधितायाचाविदिता तस्मै भागे नमो भागे नमो वासस्पतये नमो ऋषिभ्यो मन्त्रभृभ्यो मन्त्रबलिभ्यो वासमुध्यासकं शुश्रूषेण्या मनुष्येभ्यः तन्वा देवा अवन्तु ॐ सोमाये पितरो नमदस्तु ॐ शान्ति शान्ति शान्तिः सन्नो भातं पवतमातरिश्वाः सन्नः सवत सूर्यः अहानि सम्भवन्तु नः सघुं रात्रि प्रधीयतां समुक्षानो मुक्षते साभादित्यमुदयतु नः शिवानसन्तभा भवाः शुक्रधीका सरस्वतीः मातेभ्यो संरसीः विराहे भास्तुसीः वास्तु भक्त्वा भास्तु मन्त्रो भूयाः भास्तु सिक्मत्याः वास्तस्तु भूयाद्योऽस्मान्येष्टिहं च वयं विस्मः प्रतिष्ठासि प्रतिष्ठाभन्तो भूयाः मा प्रतिष्ठस्य सिक्मत्याः प्रतिष्ठस्य भूयाद्योऽस्मान्येष्टिहं च वयं विस्मः आवाति वातु भेषजम् इवातु भातु यन्त्रवः अहं विश्वस्य भेषजो देवानां दूत इव्यते द्वाभिनौ भातो भाताः सिंहोराभरावतः दक्षिण्ये अन्य आवातु परञ्जो भातु यन्त्रवः यदतो भातु गृहे इन्द्रस्य निदर्शितः ततो नो देहभेषजम् ततो नो देहभेषजीः ततो नो मम आवः वात आवाद भेषजम् सम्भोर्मयो पूर्णो हृदेः प्रण आयोगं शितार्षदेः इन्द्रस्य गृहेषि तं त्वा प्रबध्ये सकं साश्वः सः अन्ये अस्ति जेनाः भूप्रबध्ये भुवप्रबध्ये सुमप्रबध्ये भूर्भः सुमप्रबध्ये वायुं प्रबध्ये नात्मा देवतां प्रबद्धेः अस्माकं प्रबद्धेः ब्रह्मकोशं ब्रह्म प्रबद्धेः ॐ प्रबद्धेः अन्तरिक्षरं भूत्वन्तरं बृहदग्नयाः पर्वताक्षाः यया स्वस्याः स्वस्या स्वस्य मानसानीः स्वस्या स्वस्य मानसानीः प्राणापानो मुद्योर्मापातं प्राणापानो मामाहाशिष्टं मयि वेदा मयि प्रजा मयि सूर्यो भ्राजो ददातु मयि वेदा मयि
प्रजा मयि इन्द्रियं ददातु मयि वेदां मयि प्रजा मयि राजो ददातु धुतिविस्फलितपरिपातमस्मै अरिष्टनेमिः सौरभेभिः सन्नो मित्रावर्णो मानः मदः सिन्धुः गया नक्षत्र आभवधूति गया नक्षत्रयावताः सुतं भवासूतमेः भयस्वपर्णा उपयेन्द्रयन्तं हृदयो राधमानाः अवब्रह्मोत्तिदिक्षुः ॐ शान्ति शान्ति शान्तिः ॐ नमो भागेन्द्राः राजाललितारस्य भागे नमो नमो भागे नमो वासस्पतये नमो ऋषिभ्यो मन्त्रपुरुभ्यो मन्त्रपतिभ्यो मामा ऋषयो मन्त्रपुतो मन्त्रपतयः परा ब्रह्मामृतैः मन्त्रपुतो मन्त्रपतयः परा वैश्वदेवीः वासमुद्यासकं शुश्रूषेण्याः मनुष्येभ्यः कर्मा देवा अवन्तोः सोमायै नमो नमस्तोः ॐ शान्ति शान्ति शान्तिः सन्नो भातः स्वाहा सन्नः सवतु सूर्यः अहानि सम्भवन्तु नः सधुन्द्रात्रे प्रदीयतां समुक्षानो मोक्षते कामादित्यवतैतुनः स्वामसन्तमा भवः शुक्रगीता सरस्वतीः मादेव्यो सन्द्रसीः विलाये वास्तुसीः वास्तुमत्वा वास्तुमन्तो भूयाः आवास्तो शिग्मज्ञाः वास्तस्य भूयाधोऽस्मान् ज्येष्ठियं च वयं स्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूयाः आप्रतिष्ठस्य शिग्मज्ञाः प्रतिष्ठस्य भूयाधोऽस्मान् ज्येष्ठियं च वयं स्मः आमादिवादिभेषजं वादिवादिभैरवः रघुं विश्वस्याभेषजोः देवानां वायुनौ भागो भागाः आसिन्दोराभरावतः रक्षण्ये अन्य आवातु परञ्जो भातु यन्त्रवः जगतो भातु गृहेः इन्द्रस्य निदर्शितः ततो नो देहवेशयम् ततो नो देहवेशयम् ततो नो मम आवः वात आवासिवेशजम् सम्भोर्मैको भूर्णो हृदेः प्रण आयो वंशितारुषदे इन्द्रस्य प्रवेशे तन्ता प्रबध्ये सगुंसाश्वः सह अन्ये अस्तु तेनाः गुरुप्रबध्ये भुवप्रबध्ये सुवप्रबध्ये भुवप्रभस्वप्रबध्ये वायुं प्रबध्येनात्तां देवतां प्रबध्येः अस्माकं प्रबध्येः अस्याः पूर्वोक्तसङ्कल्पविधानेनाद्यकस्य देवगोत्रोभस्य वोल्तानाम्यः पुरट्टादिनक्षत्रे कुम्भरासो जातस्य सत्यनाम्यः यजमानायाः सह कुटुम्बानां महागणपतिपूजादिविषये महागणाधिपते नमः कपिलाय नमः गजकन्यकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः धूमकेतवे नमः गणाध्यक्षाय नमः बालचन्द्राय नमः उम्मेतवेशाय नमः गणाध्यक्षाय नमः बालचन्द्राय नमः गौरीपुत्राय नमः द्विजप्रियाय नमः गणेशाय नमः दिमुखाय नमः ओम दिमुखाय नमः ओम ब्रह्मकाय नमः ओम सुप्रदीपाय नमः ओम सुगणजये नमः ओम सुराध्यक्षाय नमः ओम सुरानिज्ञाय नमः ओम मान्याय नमः ओम महाकालाय नमः ओम मत्तकेशाय नमः ओम परञ्जते नमः ओम समस्तजगन्नाथाय नमः ओम स्कन्दसहोदराय नमः ओम श्रीमन्महागणाधिपतये नमः नानाविधपरिमलमन्त्रपुष्पमालिकां समर्पयामि ओम स्कन्दाय नमः ओम गुहाय नमः ओम शम्भुदाय नमः ओम बालचन्द्राय नमः ओम ब्रह्मवे नमः ओम विघ्नराय नमः ओम ऋतिकाशूलसंहारिणे नमः ओम रक्षोबलवर्ताय नमः ओम प्रवर्ताय नमः ओम उन्मताय नमः ओम देवसेनापतये नमः ओम प्रज्ञानाय नमः ओम कृपाय नमः ओम जृम्भाय नमः ओम
వజ్రంభాగే నమావం వజ్రంభాగే నమావం పరమదివ్యాగే నమావం ఏకవర్ణాగే నమావం ద్విపదవర్ణాగే నమావం త్రిపదవర్ణాగే నమావం సుమానోహరాగే నమావం చతుర్వర్ణాగే నమావం పద్యవర్ణాగే నమావం ప్రజాపతయే నమావం అహోపతయే నమావం స్వామిగర్భే నమావం అగ్నిగర్భే నమావం శివసుబ్రహ్మణ్య స్వామి నమావం గణసుబ్రహ్మణ్య స్వామి నమావం సర్వసుబ్రహ్మణ్య స్వామి నమావం వల్లిదేవసేనా సమేతస్య శివసుబ్రహ్మణ్య స్వామి దేవతాభ్యో నమావం ఓం కేశవాగే నమావం ఓం నారాయణాయ ఓం మాధవాగే నమావం ఓం గోవిందాగే నమావం ఓం విష్ణవే నమావం మధుసూదనాయ నమః ఓం త్రివిక్రమాయ నమః ఓం వామనాయ నమః ఓం శ్రీధరాయ నమః ఓం ఋషికేశాయ నమః ఓం పద్మనాభాయ నమః ఓం దామోదరాయ నమః హరయే నమః సంకర్షణాయ నమావం వాసుదేవాయ నమావం ప్రతుల్యాయ నమావం అనురుద్ధాయ నమః పురుషోత్తమాయ నమావం అదోచ్చమాయ నమావం నారసింహాయ నమః ఉపేంద్రాయ నమావం నారాయణాయ నమః నరనాయ నమావం సౌరమాయ నమావం చక్రపాణవే నమావం జనార్దనాయ నమావం జ్ఞానపంజరాయ నమః శ్రీవల్లభాయ నమః రాఘవాయ నమావం పంచాయుధాయ నమావం పాండవ దూతాయ నమః లక్ష్మీ సమేతాయ నమావం శ్రీరామదేవతాయ నమావం రామాయ నమః రామభద్రాయ నమః రామచంద్రాయ నమః వంశాయ నమః రాజీవలోచనాయ నమః రఘుపతే నమః రాజేంద్రాయ నమావం సీతారామాయ నమః రామభద్రాయ నమః నానావిధ పరిమళమంత్రపుష్పమాలికాం సమర్పయామి ప్రకృతి నమః వికృతి నమః విద్యాయ నమః సర్వభూతహితప్రదాయ నమః సత్యాయ నమః సర్వజ్ఞాయ నమః భారతే నమః వాపన్నాయ నమః పద్మాయ పద్మసుందర్యే నమః విజయ నమః స్వాహాయ నమః మహావిద్యే నమః సుధాజీ నమః సుధాజీ నమః ధన్యాజీ నమః హిరణ్యే నమః లక్ష్మీ నమః నిత్యముక్తాజీ నమః లిబావతీ నమః నిత్యే నమః దీప్తే నమః దీప్తాజీ నమః వామనదాజీ నమః వసుధారిణి నమః కమలాజీ నమః కాంతాజీ నమః కామాక్షి నమః క్రోధవల్లభాజీ నమః అనరాజీ నమః రివల్లభాయ నమః శోకాయ నమః అమృతాజీ నమః దీప్తి నమః లోకశోక వినాశిని నమః దర్పనిలయాజీ నమః కరుణాజీ నమః లోకమాత్రి నమః హస్తాజీ నమః పద్మాక్షి నమః పద్మసుందర్యే నమః పద్మముఖాజీ నమః పద్మముఖే నమః పద్మనాభప్రియాజీ నమః రమ్యాజీ నమః పద్మమాలధారిణీ నమః దేవీ నమః సర్వప్రదధారిణీ నమః నమోక్తాజీ నమః అద్భుతాజీ నమః అధికారాజ్య సంపన్నాజీ నమః ఓం నమామి ఉపేశ్వరీ నమః ఓం నానావిధ పరిమళమంత్రపుష్పమాలికాం సమర్పయామి శివాజీ నమః మహేశ్వరాజీ నమః సాంబరీ నమః పినాకినీ నమః శశిశేఖరాజీ నమః వామదేవాజీ నమః విరూపాక్షాజీ నమః కవర్దినీ నమః నీలలోహితాజీ నమః శంకరాజీ నమః శూలపాణవే నమః తత్వాంజలి నమః విష్ణువల్లభాజీ నమః శివిష్ఠాజీ నమః అంబికానాథాజీ నమః శ్రీకంఠాజీ నమః భక్తవత్సలాజీ నమః భవాజీ నమః సర్వాజీ నమః లోకేశవీ నమః శివప్రియాజీ నమః ఉగ్రాజీ నమః భూతపతయీ నమః అహిగర్భాజీ నమః దిగంబరాజీ నమః అష్టమూర్తయే నమః స్వాస్తికాజీ నమః శుద్ధి విగ్రహాజీ నమః సనాతనాజీ నమః తారకాజీ నమః పరమేశ్వరాజీ నమః పరమార్థాజీ నమః త్రికాగ్నికాలాజీ నమః కాలాగ్నిరుద్రాజీ నమః నీలకంఠాజీ నమః మృత్యుంజయాజీ నమః సర్వేశ్వరాజీ నమః సదాశివాజీ నమః నానావిధ పరిమళ మంత్ర పుష్పమాలికాం సమర్పయామి మంత్రపుష్పం రసాంగులం దురందోపం దురందం చాహమోహరం కవిరాజ సంయుక్తేన ధూపో భామాగ్రే చలాహ ధూపమాగ్రాపయామి సాక్షాత్ దీపం దర్శయామి దివ్యజ్యోతినమోస్తుతే దీపం దర్శయామి నారీకేర కల్లిపల తాంబూలం సమర్పయామి ప్రాణాయ స్వాహ పానాయ స్వాహ వ్యానాయ స్వాహ సమానాయ స్వాహ పరబ్రహ్మణే
इदं महानैवेद्यं समर्पयामि राजाधिराजाय प्रसन्नसाहिने वयं वै हिरणाय कुर्महे समे कामान् कामकामान् कामेश्वरो वै हिरणो ददातु वीराय वै तृणाय महाराजाय ते नमः तात्वेष्णो वरमं वरं प्रजापश्यन्तु सूर्यः दिवे जरच्चराचकं विष्णो यत्परमं पदं पर्याप्तरायाश्च सर्वस्य सिद्धेः सर्वमेव आप्नोति सर्वं जयति राजाय प्रगण्यसाहिने नमो वयं वै हिरणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु पूर्वोक्त संकल्प विधानेन अद्यस्य वर्गानाम्यापरट्टाज नक्षत्रे कुम्भराशो जातस्य सर्गे नाम्याः अलेन्धानाम्याः अंडरीनाम्याः आयुष्य होमात्याद्यकर्षि अस्याः यजमान्यायाः सकलद्रोषपरिहारार्थम् आयुष्य होमाद्यम् अद्यकर्ष्य आदौ श्रीमहागणपतिः होमाद्यम् अद्यकरिष्ये चत्वारि पश्चिमान्ते पूर्वान्ते एकं द्वे त्रीणि चत्वारि दक्षिणान्ते स्वाहा एकं द्वे त्रीणि चत्वारि यज्ञान्ते मध्ये स्वाहा त्रीणि चत्वारि ॐ भूर्भुवस्सुः स्वाहा प्रजापतिरं नमः गणपतिं हवामहे कविं कवीनामुपस्रवस्रवम् ज्येष्ठराजं ब्रह्मणस्पदान शृण्वन्नोतिभिः स्वाहा श्रीमहागणाधिपतये स्वाहा श्रीमहागणाधिपतये नमो गणपतिं हवामहे कविं कवीनामुपस्रवस्रवम् ज्येष्ठराजं ब्रह्मणस्पदान शृण्वन्नोतिभिः स्वाहा श्रीमहागणाधिपतये स्वाहा श्रीमहागणाधिपतये नमो गणपतिं हवामहे कविं कवीनामुपस्रवस्रवम् ज्येष्ठराजं ब्रह्मणस्पदान शृण्वन्नोतिभिः स्वाहा श्रीमहागणाधिपतये स्वाहा श्रीमहागणाधिपतये नमो गणपतिं हवामहे कविं कवीनामुपस्रवस्रवम् ज्येष्ठराजं ब्रह्मणस्पदान शृण्वन्नोतिभिः स्वाहा श्रीमहागणाधिपतये स्वाहा श्रीमहागणाधिपतये नमो गणपतये नमो गणपतये नमः प्रमदपतये नमस्ते हस्तलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा श्रीमहागणाधिपतये स्वाहा श्रीमहागणाधिपतये नमो गणपतये नमः गणपतये नमः प्रमदपतये नमस्ते हस्तलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा श्रीमहागणाधिपतये स्वाहा श्रीमहागणाधिपतये नमो गणपतये नमः गणपतये नमः प्रमदपतये नमस्ते हस्तलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा श्रीमहागणाधिपतये स्वाहा श्रीमहागणाधिपतये नमो भद्रं कर्णे विष्णुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागं सुष्टुनोभिः रसेमदेवैदं निधाय स्वाहा श्रीमहागणाधिपतये स्वाहा श्रीमहागणाधिपतये नमो स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताञ्चोरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु स्वाहा श्रीमहागणाधिपतये स्वाहा श्रीमहागणाधिपतये नमो मामलं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं दत्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि स्वाहा श्रीमहागणाधिपतये स्वाहा श्रीमहागणाधिपतये त्वं नमो साक्षादात्मासि नित्यमृतं वच्मि सत्यं वच्मि अवत्वं माम अवक्तारम् अवश्रोतारम् अवधातारम् स्वाहा श्रीमहागणाधिपतये स्वाहा श्रीमहागणाधिपतये नमो अवधातारो अवानोचानमवशिष्टम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोत्थात्तात् अवधरात्तात् सर्वदं मां पायिवायुधमन्तात् स्वाहा श्रीमहागणाधिपतये स्वाहा श्रीमहागणाधिपतये नमो ब्रह्ममयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्म
विष्णवे स्वाहा श्री महागणाधिपति स्वाहा श्री महागणाधिपति नमः सर्वं जगदिदं सत्त्वो जायते सर्वं जगदं तत्त्वतिष्ठते सर्वं जगदं त्वयिलयमेषति सर्वं जगदं त्वयि प्रत्येते त्वं भूमिरापो नलो निलो नमः तं चत्वारि वाक्पदानि स्वाहा श्री महागणाधिपति स्वाहा श्री महागणाधिपति नमः गुणत्रयातीतः तमावस्त्रातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारास्थितो नित्यं स्वाहा श्री महागणाधिपति स्वाहा श्री महागणाधिपति नमः शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं स्वाहा श्री महागणाधिपति स्वाहा श्री महागणाधिपति नमः ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वं अग्नि त्वं वायु त्वं सूर्य त्वं चन्द्रमा त्वं ब्रह्मवद्भवस्वरं स्वाहा श्री महागणाधिपति स्वाहा श्री महागणाधिपति नमः नादे पूर्वमुच्चार्य वर्णादे सदनन्तरं कारेण बुद्धं एतत् मनस्वरूपं मकारपूर्वरूपं स्वाहा श्री महागणाधिपति स्वाहा श्री महागणाधिपति नमः मकारपूर्वरूपं मकारो मध्यमरूपं अनुस्वारस्यान्तरूपं भिन्दरुत्तररूपं नादसन्धानं सगंहिता सन्देः सैष गणेश विद्यागणकरजिः निसर्गायत्रे सन्ता स्वाहा श्री महागणाधिपति स्वाहा श्री महागणाधिपति नमः ॐ गणपतिर्देवताय स्वाहा श्री महागणाधिपति स्वाहा श्री ॐ महागणाधिपति गं गणपतये नमो नमः स्वाहा श्री महागणाधिपति स्वाहा श्री महागणाधिपति नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा श्री महागणाधिपति स्वाहा श्री महागणाधिपति नमः एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं धरं च वरदं हस्ते बिभ्राणं मूषकध्वजं स्वाहा श्री महागणाधिपति स्वाहा श्री महागणाधिपति नमः रक्तं लम्बोदरं श्रुत्पकर्णकं रक्तवांसं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुबोधितं स्वाहा श्री महागणाधिपति स्वाहा श्री महागणाधिपति नमः भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात्परं स्वाहा श्री महागणाधिपति स्वाहा श्री महागणाधिपति नमः एवं ध्यायति यो नित्यं स योगी योगिनां वर स्वाहा श्री महागणाधिपति स्वाहा श्री महागणाधिपति नमः ॐ नमो व्रातपतिये नमः गणपतिये नमः प्रमदपतिये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने सुस्ताय श्रीवरदमूर्तये नमो नमः स्वाहा श्री महागणाधिपति स्वाहा श्री महागणाधिपति ॐ नमो व्रातपतिये नमः गणपतिये नमः प्रमदपतिये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने सुस्ताय श्रीवरदमूर्तये नमो नमः स्वाहा श्री महागणाधिपति स्वाहा श्री महागणाधिपति ॐ नमो व्रातपतिये नमो गणपतिये नमः प्रमदपतिये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने सुस्ताय श्रीवरदमूर्तये नमो नमः स्वाहा श्री महागणाधिपति स्वाहा श्री महागणाधिपति नमः ओम महागणपति होम धर्मणि मध्ये संपादिता मंत्र तंत्र सुरवरनायुधादिप्रायश्चित्तार्थं प्रायश्चित्तमन्तकरिष्यं भो स्वाहा भो स्वाहा भो स्वाहा ॐ भो स्वाहा प्रजापतये इदं नमः ओम सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद स भूमिं विश्वतो भूत्वा अत्यतिष्ठद्दशाङ्गुलस्वाहा पुरुषाय नारायणाय स्वाहा पुरुषाय नारायणाय नमः वेदगं सर्वं यद्भूतं निष्ठभव्यं उदामृतत्वस्येषाणः यदग्नेनातिरोधे स्वाहा पुरुषाय नारायणाय स्वाहा पुरुषाय नारायणाय नमः एतावानस्य महिमा दोऽध्यायगश्च पुरुषः पादोऽस्य विश्वभूतानि त्रिपादश्च अमृतं दिवे स्वाहा पुरुषाय नारायणाय स्वाहा पुरुषाय नारायणाय नमः त्रिपादोद्भवदयेत् पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं वक्रामदे शासनानसने अदे स्वाहा पुरुषाय नारायणाय स्वाहा पुरुषाय नारायणाय नमः तस्मात् विराजजायता विराजो अधिपुरुषः सजातो अत्यरिष्टत पश्चात् भूमिवदो पुरस्वाहा पुरुषाय नारायणाय स्वाहा पुरुषाय नारायणाय नमः यत्पुरुषेण हविषा देवायज्ञमतन्वता वसन्तो अस्य सीदाज्यौ ग्रीष्महिद्मशरद्धविस्वाहा पुरुषाय नारायणाय स्वाहा पुरुषाय नारायणाय नमः सप्तास्यासन् परिदयः त्रिसप्तः समितः कृताः देवाय यज्ञं तन्वानाः अबद्धं पुरुषं पशुं स्वाहा पुरुषाय नारायणाय स्वाहा पुरुषाय नारायणाय नमः तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमकृतः तेन देवाय यजन्ता साध्यार्षे स्वाहा
तमेवं विद्वान् न हृदयः भवति नान्यः पन्थायनाय विद्यते स्वाहा पुरुषाय नारायणाय स्वाहा पुरुषाय नारायणाय यज्ञेन यज्ञमयजन्तु देवान्तानि धर्माणि प्रथमान्यासन्नलेहनाकं महिमानः सिद्धन्ते यत्र पूर्वे साध्या सन्ति देवाः स्वाहा पुरुषाय नारायणाय स्वाहा पुरुषाय नारायणाय अद्य सम्बोधं पृथिव्यैरसाच्च विश्वकर्मणः समवर्ततानि तस्य त्वष्टावितद्रूपमेति चक्षुर्दश विश्वमाजानमग्रे स्वाहा पुरुषाय नारायणाय स्वाहा पुरुषाय नारायणाय वेदाहमेनं पुरुषं महान्तौ आदित्यवर्णं तपसः परस्तात् तमेवं विद्वान् हृदयः भवति नान्यः पन्था विद्यते नाय स्वाहा पुरुषाय नारायणाय स्वाहा पुरुषाय नारायणाय प्रजापतिश्चरति गर्भे अन्तः जायमानो बहुधा विजायते नस्य धीरा परिजानन्ति योनिनो मरीचीनां पदमिच्छन्ति वेदतः स्वाहा पुरुषाय नारायणाय स्वाहा पुरुषाय नारायणाय यो देवेभ्यो आदपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे स्वाहा पुरुषाय नारायणाय स्वाहा पुरुषाय नारायणाय नमो मारुतं ब्राह्मं जनयन्तः देवाग्रे तदब्रुवन्नयस्वैवं ब्राह्मणो विद्यातस्य देव अशन्वसे स्वाहा पुरुषाय नारायणाय स्वाहा पुरुषाय नारायणाय नमः श्रेष्ठ देवश्रेष्ठ पत्नो भूताग्रे पार्श्वे नक्षत्राणि रूपम् अशिरौ व्याप्तौ इष्टं मनिषाणां मनिषाणा सर्वं मनिषाणा स्वाहा पुरुषाय नारायणाय स्वाहा पुरुषाय नारायणाय ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा पुरुषाय नारायणाय स्वाहाय हिरण्यवर्णाय सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महाबः स्वाहा महाबः जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामस्तं पुरुषानहं स्वाहा कमले कमलालये प्रसीद प्रसीद ॐ ऐं ह्रीं श्रीं श्रीमहालक्ष्म्यै स्वाहा लक्ष्मी तन्नाम आश्वपूर्वामृतमध्यामस्तिनाथः प्रबोधिनीं श्रियं देवी पपह्वये श्रीर्मा देवी सदां स्वाहा ॐ ऐं ह्रीं श्री कमले कमलालये प्रसीद प्रसीद ॐ ऐं ह्रीं श्री महालक्ष्मी स्वाहा महालक्ष्मी तन्नाम सोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिह पह्वये श्रियं स्वाहा ॐ ऐं ह्रीं श्री कमले कमलालये प्रसीद प्रसीद ॐ ऐं ह्रीं श्री महालक्ष्मी स्वाहा महालक्ष्मी तन्नाम चन्द्रां प्रभासां मनसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं चरणमहं प्रपद्ये लक्ष्मीर्मेण धृतां त्वां वृणे स्वाहा ॐ ऐं ह्रीं श्री कमले कमलालये प्रसीद प्रसीद ॐ ऐं ह्रीं श्री महालक्ष्मी स्वाहा महालक्ष्मी तन्नाम आदित्यवर्णे तपसोऽजातो वनस्पतिस्थो वृक्षोदबिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्म्यै स्वाहा ॐ ऐं ह्रीं श्री कमले कमलालये प्रसीद प्रसीद ॐ ऐं ह्रीं श्री महालक्ष्मी स्वाहा महालक्ष्मी तन्नाम उपैतुमां देवसखः कीर्तिश्च मणिनाथः आधुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे स्वाहा ॐ ऐं ह्रीं श्री कमले कमलालये प्रसीद प्रसीद ॐ ऐं ह्रीं श्री महालक्ष्मी स्वाहा महालक्ष्मी तन्नाम चन्द्रिमासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभोजमसमृद्धिं च सर्वां निर्नद मे गृहात् स्वाहा ॐ ऐं ह्रीं श्री कमले कमलालये प्रसीद प्रसीद ॐ ऐं ह्रीं श्री महालक्ष्मी स्वाहा महालक्ष्मी तन्नाम गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्गरीशिनीं ईश्वरीकं सर्वभूतानां तामिह पप्पये श्रियं स्वाहा ॐ ऐं ह्रीं श्री कमले कमलालये प्रसीद प्रसीद ॐ ऐं ह्रीं श्री महालक्ष्मी स्वाहा महालक्ष्मी तन्नाम कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीं स्वाहा ॐ ऐं ह्रीं श्री
कमले कमलालये प्रसीद प्रसीद ओम ऐं ह्रीं श्री महालक्ष्मी स्वाहा महालक्ष्मी तन्नाम आद्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महामः स्वाहा ओम ऐं ह्रीं श्री कमले कमलालये प्रसीद प्रसीद ओम ऐं ह्रीं श्री महालक्ष्मी स्वाहा महालक्ष्मी तन्नाम आद्रां यक्षरणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महामः स्वाहा ओम ऐं ह्रीं श्री कमले कमलालये प्रसीद प्रसीद ओम ऐं ह्रीं श्री महालक्ष्मी स्वाहा महालक्ष्मी तन्नाम तां महामः जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं प्रबोधं गावदास्य स्वां विन्देयं पुरुषानहं स्वाहा ओम ऐं ह्रीं श्री कमले कमलालये प्रसीद प्रसीद ओम ऐं ह्रीं श्री महालक्ष्मी स्वाहा महालक्ष्मी पद्मप्रिये पद्मिने पद्महस्ते पद्मालये पद्मदलायताक्षी विष्णुप्रिये विष्णुमनानुकूले तत्पादपद्मं मयि सन्निधत्वा स्वाहा ओम ऐं ह्रीं श्री कमले कमलालये प्रसीद प्रसीद ओम ऐं ह्रीं श्री महालक्ष्मी स्वाहा महालक्ष्मी ॐ महादेवे च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा महालक्ष्मी तन्नाम ॐ महादेवे च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा महालक्ष्मी ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा महालक्ष्मी नमः नारायण होम कर्मणे मध्ये संभावित मंत्र तंत्र सिद्धार्थं रायसितो मन्त्रगलिन्यं भस्वः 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 प्रजापतये इदं नमः ॐ यं संकल्पित प्रकारेण अस्य लक्ष्मीनारायण होमाख्य कर्मणे महागणपति होमाख्य कर्मणे अद आयुष्य होमं च करिष्ये आचार्यमुखेन कारयिष्ये अद देवगोत्राद्भवस्य पुनर्जात नक्षत्र कुम्भराशो जातस्य ओल्गा नामधेयस्य देवगोत्राद्भवस्य सर्गे नामधेयस्य लेनार्डा नामधेयस्य आन्ध्रे नामधेयस्य अस्य आयुष्य होमाख्यं करिष्ये ब्रह्मा ब्रह्मणा उच्चहार पाणे शिरा वृद्धिवासा पिनाकी ईशानो देवस्तनमायुर्ददातो तस्मै च भौमिनभिषाकुतेन स्वाहा आयुर्देवताये स्वाहा आयुर्देवताये नमः विभ्राजमाना शरीरस्य मध्यात् रोचमानो गुरुराचिर्म आगात् समृत्युभाषा नवमन्नदात्यो घोराणि आयुषेनो गुणमस्तु देव स्वाहा आयुर्देवताये स्वाहा आयुर्देवताये नमः ब्रह्मज्योति ब्रह्मपत्नि सुगर्भं यमाददात् पुरुरूपं जयन्तं सुवर्णरम्भगृहमर्कमर्घ्यं तायुमाशो मध्यमयो घृतेन स्वाहा आयुर्देवताये स्वाहा आयुर्देवताये नमः श्रियं लक्ष्म्यौ मौ बलमम्बिकां गाषष्ठीं क्षयामिन्द्रसेनेत्युदाहुः तां विद्यां ब्रह्मयोनिगं सर्वरूपाहिमेषु सर्पयोनो घृतेन स्वाहा आयुर्देवताये स्वाहा आयुर्देवताये नमः दाक्षायन्न सर्वयोषस्तु योऽन्योषा सरसो विश्वरूपा विरूपाः सुया सुना सुपतया सयोध्या आयुषेणो कृतमिदं जुषन्तां स्वाहा आयुर्देवताये स्वाहा आयुर्देवताये नमः दिव्यागणा बहुरूपा पुराणा आयुच्चिदोरः प्रमथन्न वीरान् तेभ्यो जुहोमि बहुधा घृतेन मानस्प्रजारीरकम् भूतवीरान् स्वाहा आयुर्देवताये स्वाहा आयुर्देवताये नमः एकः पुरस्ताद्यैदं बभूव यतो बभूव भुवनस्य गोपाः यवं नेति भुवनगं साम्बराय स नो हृवागमीशयेस्तु देव स्वाहा आयुर्देवताये स्वाहा आयुर्देवताये नमः अस्मान् रुद्रानादित्यान् मनतोऽध्यासाभ्यान् भवोन् वृक्षान् गन्धर्वागस्य पितृगस्य विश्वान् भृगोन् सर्वागस्थां गरसो सर्वान् तुदागं भूत्वा स्वायुष्य महायमासत्पद स्वाहा आयुर्देवताये स्वाहा आयुर्देवताये नमः विष्णो त्वं नो अन्तमश्चर्मश्च नभ्यस्य
प्रतेधारामनुष्ठित उद्धं द्रुहते अक्षितं स्वाहा आयुर्देवतायै स्वाहा आयुर्देवताय नमः ॐ यो ब्रह्मा ब्रह्मणा उच्चहार प्राणे शिरा पृथ्वीवासा पिनाकी ईशानो देवस्य न आयुर्धुला तस्मै जुहोमि अभिषाकुतेन स्वाहा आयुर्देवतायै स्वाहा आयुर्देवताय नमः विभ्राजमाना शरीरस्य मद्रा दोषमानो गुरुरचर्म आगात् समृत्युपाशामुपद्य घोरानिषु घेषेनो गुतमस्तु देव स्वाहा आयुर्देवतायै स्वाहा आयुर्देवताय नमः ब्रह्मज्योतिर्ब्रह्मभक्तिसगर्भन्यमाददात्पुररूपं जयन्तं सुवर्णरम्बर्मर्कं धायुमसे वर्धयते कृतेन स्वाहा आयुर्देवतायै स्वाहा आयुर्देवताय श्रियं नमः लक्ष्म्यौ मौ बलमम्बिकां सा षष्ठीं यामिन्द्रिसेनो धेत्यादाहुः तां विद्यां ब्रह्मयोनिगं स्वरूपामिहायुषे तस्पयते घृतेन स्वाहा आयुर्देवतायै स्वाहा आयुर्देवताय नमः दाक्षायन्न सर्वयान्यानो या सहस्रशो विश्वरूपा विरूपाः सनो शताशपतया सयोध्या आयुषेनो गुटमिदं विशन्तां स्वाहा आयुर्देवतायै स्वाहा आयुर्देवताय नमः दिव्यगणावहुरूपाः पुराणा आयुश्चितो प्रथमन्न वीरान् तेभ्यो जुषामि बहुधा कृतेन मान प्रजारीरगं विजने वीरान् स्वाहा आयुर्देवतायै स्वाहा आयुर्देवताय नमः एकपुरस्तादेधं बभूव यतो बभूव भुवनस्य गोपाः यमेषेति भुवनगं स्वां परायो सनो हविर्गमाय देव स्वाहा आयुर्देवतायै स्वाहा आयुर्देवताय नमः वसुन् रुद्रानादित्यान् मरोधरा साध्यान् बभूनिक्षां गन्धर्वागश्च पितृगश्च विश्वान् भृगोन् सर्वागश्चार्षन्वामृतगं हृत्वा स्वायुष्यामया सस्वति स्वाहा आयुर्देवतायै स्वाहा आयुर्देवताय विष्णोत्वं न अन्नमश्चर्यसहस्य प्रतेधारामनुष्ठित उत्थं द्रुहते अक्षितं स्वाहा आयुर्वेदाय स्वाहा आयुर्देवताय ॐ शान्ति शान्ति शान्तिः आयुष सूर्यपूजनकार्ये सूर्यध्यानं प्रवक्ष्यामि आत्मपीडापशान्ति स्वाहा सूर्याय आयुर्वर्धतां स्वाहा मुच्चनदाय वरदां स्वाहा मुच्चनदाय वरदां स्वाहा सूर्यग्रहाय ध्यानं प्रवक्ष्यामि मनः पीडोपशान्ति स्वाहा मृत्युनश्चिताय वरदाय स्वाहा मृत्युनश्चितो भूर्भुवः स्वाहा मुच्चनदाय वर्तं भुव स्वाहा मुच्चनदाय वर्तं भुव स्वाहा मुच्चनदाय वर्तं शुभ स्वाहा मृत्युनश्चिताय वरदां भूर्भुवः स्वाहा चन्द्रग्रहाय इदं नाम पुजारिष्टेतु सम्प्राप्य भोजनकाले भोजनध्यानं प्रवक्ष्यामि लोकपीडापशान्ति स्वाहा अन्यग्रहाय स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा पूजाग्रहाय नमः पुजारिष्टेतु सम्प्राप्य भोजनकाले भोजनध्यानं प्रवक्ष्यामि भूतपीडापशान्ते स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा बुधग्रहाय नमः गुरुवायुर्ते सम्प्राप्ते गुरुपूजनकाले गुरुध्यानं प्रवक्ष्यामि भूतपीडापशान्ते स्वाहा स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा बृहस्पतिग्रहाय नमः ओम शुक्राविष्टेतु सम्प्राप्ते शुक्रभोजनकाले शुक्रध्यानं प्रवक्ष्यामि पत्ते पीडापशान्ते स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा मृत्युनश्चिताय वरदां स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा शुक्रग्रहाय नमः ओम शनिवारिष्टेतु सम्प्राप्ते शनि भोजनकाले ध्यानं प्रवक्ष्यामि प्राणपीडापशान्ते स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा ओम शुक्राय नमः शनिवारिष्टेतु सम्प्राप्ते शनि भोजनकाले सम्प्राप्ते राहु भोजनकाले राहु ध्यानं प्रवक्ष्यामि चक्षुपीडापशान्ते स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा मृत्युनश्चिताय वरदां भुव स्वाहा राहु ग्रहाय नमः
स्वाहा हेतुगणाय इदं नमः आदित्याय च सोमाय मंगलाय च बुधाय च गुरु शुक्र शनितस्य राहवे केतवे नमो नमः स्वाहा आदित्याय नवग्रह देवताय स्वाहा आदित्याय नवग्रह देवताय इदं नमः अग्निं दूतं इंद्रावती वसुंधुताय च लोकपालकाय स्वाहा लोकपालक देवताय नमः अग्निं दूतं प्रणीमहे ओम विश्ववेद सम्मस्य यज्ञस्य सुकृतम् आगे लोकपालक देवताय नमः यमस्य नाथाय राजा चक्रवर्ती धर्मराज लोकपालकाय भूषण पराः भूषण पराः परा निरुद्ध ग्रहणावली मुद्रे स्वाहा वाम नैरुत लोकपालकाय स्वाहा नैरुत लोकपालक इमं व्यवनासुरे वामेव स्वराजके स्वाहा वायु लोकपालकाय स्वाहा वायुवती केतवती नाद वायु लोकपालकाय स्वाहा वायु लोककुबेर रातो चक्र रेखा अरुन्धतः कुबेर लोकपालकाय स्वाहा कुबेर लोकपालक देवताय नमः ईशान सर्वज्ञानेश्वर सर्वभूतानां ब्रह्मादिदेव ब्रह्मणादिदेव ब्रह्मा शिवामे अच्युता शिवं स्वाहा ईशान लोकपालक देवताय स्वाहा ईशान लोकपालक देवताय इदं नमः भयंकराय स्वाहा भयंकराय इदं नमः ऊर्ध्वपुरुषाय स्वाहा ऊर्ध्वपुरुषाय वासवासाय स्वाहा आप्ताक्षरेभ्यः इदमेव स्वाहा वेदानमेव भवनहाय स्वयमहे प्रकृतनादिशस्व सन्नयेदिभ्यपदेशं सदस्वदे स्वाहा वास्तुपुरुषाय इदं नमः अस्याः यजमान्याय देवगोत्रोऽपश्य वोल्गानामदेस्याः कुम्भराशो जातस्य अस्याः देस्याः सख्ये नामदे अस्याः यजमान्याय मुख्योत्पादयमालय भगवान् मोचा मोचा आयुर्भद्य वद्य दीर्घायुष्मदेव गुरु गुरु स्वाहा सर्गे नामदेव ओगा नामदेवस्य मुच्चार पाले पाले रोगान मध्य मध्य आयुर्मध्य मध्य दीर्घायुष्मदेव साजो भगवान की नमस्कार कवि मदन मुच्चार मुक्षेवं तथा गस्वाहा अमृत मृत्युंजयाय नामद्रय पकमजामहे संदिन पुष्टिवर्धन ओम संचास्याः देवगोत्रायाः सर्गे नाम्याः स्य मुच्चार पाले पाले रोगान मध्य मध्य आयुर्मध्य मध्य दीर्घायुष्मदेव गुरु गुरु ओम सहस्रार कवि मदन मुच्चार मुक्षेवं तथा गस्वाहा अमृत मृत्युंजयाय नामद्रय पकमजामहे संदिन पुष्टिवर्धन ओम संचाः देवगोत्र ध्वजलना धानमदेश प्रत्यात् पाल्या पाल्या रोगान मोचे मध्य आयुर्मध्य मध्य दीर्घायुष्मदेव गुरु गुरु ओम सहस्रार कवि मदन मुच्चार मुक्षेवं तथा गस्वाहा जय नमः पकमजामहे संदिन पुष्टिवर्धन ओम संचाः देवगोत्र ध्वजलना प्रत्यात् पाल्या पाल्या रोगान मोचे मध्य आयुर्मध्य मध्य दीर्घायुष्मदेव गुरु गुरु ओम सहस्रार कवि मदन मुच्चार मुक्षेवं तथा गस्वाहा अमृत मृत्युंजयाय नामद्रय पकमजामहे संदिन पुष्टिवर्धन ओम संचाः मुच्चार पाणी वाले भगवान मोचे मध्य आयुर्मध्य मध्य दीर्घायुष्मदेव गुरु गुरु ओम सहस्रार कवि मदन मुच्चार मुक्षेवं तथा गस्वाहा राइट चलाते ना कैसे वाले हो मां स्वाहा स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय स्वाहा विष्णवे स्वाहा मधुसूदनाय स्वाहा श्रीकृष्णाय स्वाहा वामनाय स्वाहा श्रीधराय स्वाहा ऋषिकेशाय स्वाहा पद्मनाभाय स्वाहा दामोदराय स्वाहा संकर्षणाय स्वाहा अनिरुद्धाय स्वाहा अदक्षाय स्वाहा श्रीकृष्णाय स्वाहा श्रीकृष्ण परब्रह्मणे नमो नमः नमः एकं दिवे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश नवानि निक्षिप्य पूर्णाहुति सर्वं वै पूर्णाहुति सर्वमेव अंतरिक्षगं शान्तं वायुना शान्तं तन्मे शान्तं सुजगं समयितो यौ शान्ता सादित्येन शान्ता शमे शान्ता सुजगं
सर्वशान्तामह्यं द्विपदे चतुष्पदे स्वाहा पूर्णाहुतिं नमः वां पुष्पं वेदाहं पुष्पवान् प्रजावान् वसनान् भवति चन्द्रमाता अपाहां पुष्पाहां पुष्पवान् प्रजावान् वसनान् भवति एवं वेदा योगामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति आयतनं वेद आयतनवान् भवति आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वाजर्वापामायतनम् आयतनवान् भवति यो वायो अरायायतनं वेद आयतनवान् भवति आपो वै आयो आयतनं आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् असौ वैतपन्नमायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति एवं वेद योपमायतनं वेद आयतनवान् भवति चन्द्रमा वा आयतनवान् भवति यच्चन्द्रमसमायतनं वेद आयतनवान् भवति आपो वै चन्द्रमसायतनम् भवति एवं वेद योपमायतनं वेद आयतनवान् भवति नक्षत्राणि पापमायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् यो एवं वेद योपमायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् यः भवति पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वा पर्जन्यस्यायतनं आयतनवान् भवति एवं वेद योपमायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद यो सुयां प्रतिष्ठितां वेद प्रतिष्ठति राजाधिराजाय प्रसयसाहिने नमो वै श्रवणाय कुर्महे समे कामान् कामकामाय नम्यो रामेश्वरो वै श्रवणाय वै श्रवणाय महाराजाय नमः पर्याप्यानन्तरायाय सर्वस्तोमादिरात्रिमुत्तममहद्भवति सर्वस्याच्चे सर्वस्य विद्ये सर्वमेव तेनाम् सर्वं जयति राजाधिराजाय प्रसयसायिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मध्यं कामेश्वरो वै श्रवणोदरातो शतमानं भवति शताय पुरुषशतेन्द्रियायुष्येवेन्द्रिये प्रतिष्ठति योजना आयुर्देवता परिपूर्ण अनुग्रह प्राप्तिरस्तु